नमो नमः सुधीभ्यः सर्वेभ्यो भवद्भ्यः बहुदिवसव्यवधानानन्तरम् अद्य पुनः एकवारं सिद्धान्तकौमुद्याः तिङन्तप्रकरणस्य द्वादिगणपाठः प्रारभ्यते। तत्र नवनवतिः पाठाः पूर्वं सम्पन्नाः आसन्। अद्य शततमः पाठः प्रारभ्यते। नवनवतितमे पाठे गुपुरक्षणे इति धातोः रूपाणि निःशेषेण सर्वेषु लकारेषु निगदितानि। ततः अग्रे अद्य धूपसन्तापे इत्यारभ्य यथासम्भवं केषाञ्चित् धातूनां रूपाणि उच्यन्ते। धातुरस्ति धूपसन्तापे। सन्तापः सन्तपनं पीडनं, तत्र अर्थे वर्तते धूपधातुः। पकारान्त अन्त्यस्य अकारस्य संज्ञा वर्तते, पकारान्तोऽयं धातुः वर्तते। अस्मात् धूपधातोः गुपु धूप विच्छि पणि पनिभ्य आयः इति सूत्रेण येन गुप् धातोः आयः प्रत्ययो विहितः, तेनैव सूत्रेण धूप धातोः अपि आयः प्रत्ययो भवति। स च स्वार्थे भवति। प्रकृत्यर्थातिरिक्तः स्वकीयः अर्थः तस्य कश्चन नास्ति। स्वं प्रकृतिः तस्य अर्थः एव स्वार्थः। यः अर्थः धातोः वर्तते स एव अर्थः आय प्रत्ययान्तस्यापि वर्तते। सोऽपि धातुर्भवति। धूप धातोः गुपु धूप विच्छि पणि पनिभ्य आयः इति सूत्रेण आय प्रत्यये कृते धूप आय सम्मेलने धूपाय इति रूपं भवति। अयम् आय प्रत्ययः अकारान्तः अस्ति। धूपाय इत्यस्य धातुसंज्ञा भवति। सनाद्यन्ता धातवः इति सूत्रेण। सनाद्यन्ताः के सन्ति इति सर्वम् उक्तमेव प्राक्। द्वादशामी सनादयः, सन् क्यच् काम्यच् इत्यादि द्वादश प्रत्ययाः सन्ति सनादयः। तदन्तानां धातुसंज्ञा भवति। सनाद्यन्तर्गतः प्रत्ययः अस्ति आयः, अतः आय प्रत्ययान्तस्य धातुसंज्ञा भवति। यथा गोपाय इत्यस्य धातुसंज्ञा कृता तथैव धूपाय इत्यस्यापि धातुसंज्ञा भवति। इदानीं धातुः जातः धूपाय। अस्मात् धातोः लटि तिपि शपि यतो गुणे इति पररूपे धूपाय इति अकारस्य शपः अकारस्य च द्वयोः अकारयोः पररूपे अकारे एकादेशे कृते रूपाणि भवन्ति। लटि लकारे धूपायति धूपायतः धूपायन्ति, धूपायसि धूपायथः धूपायथः, धूपायामि धूपायावः धूपायामः। लिटि लकारे आर्धातुक विवक्षायां विकल्पेन भवन्ति आयादयः प्रत्ययाः। आयादय आर्धातुके वा। आयादयः के सन्ति आयः इयं णिङ्। एतदन्ताः ये धातवः सन्ति तेभ्यः धातुभ्यः आर्धातुक प्रत्यय विवक्षायाम् आयः विकल्पेन भवति। अतः एकं रूपम् आय प्रत्ययान्तस्य भवति, अन्यद् रूपं मूलधातोः आय प्रत्यय प्रकृतेः एव भवति। लिट् लकारः आर्धातुक संज्ञकः अस्ति।
केन सूत्रेण भवति? लिट् लकारस्य आर्धातुक संज्ञा, लिट् लकारस्य आर्धातुक संज्ञा अस्ति। केन सूत्रेण अस्ति? लिट् च लिडादेशस्तिङ् आर्धधातुक संज्ञः स्यात्। लिडादेशाः ये तिङः ते आर्धधातुक संज्ञकाः भवन्ति। लिडादेशाः आर्धधातुकाः सन्ति, अतः तद् विवक्षायाम् आय प्रत्ययः विकल्पेन भवति। आय प्रत्यये कृते धूपाय इति धातुः, तस्य रूपाणि भविष्यन्ति। आय प्रत्ययाभावे धूप इति धातुः, तस्य रूपाणि भविष्यन्ति। आय प्रत्ययान्तात् लिटि लकारे आम् प्रत्ययो भवति। कास्यने काच आम् वक्तव्यः इति वार्तिकेन उक्तं पूर्वं वार्तिकं। कास् प्रत्ययाद् आम मन्त्रे लिटि इति सूत्रे वार्तिकम् अस्ति। कास्यने काच आम् वक्तव्यः। कास् धातोः अनेकान्तात् अनेकाचश्च धातोः, ते धातोः प्रत्ययान्ता वा भवन्तु अप्रत्ययान्ताः उपदेशिकाः वा भवन्तु। ये धातवः सन्ति अनेकाचः, तेभ्यः सर्वेभ्यः किं भवति? लिटि लकारे परे आम् प्रत्ययो भवति। धूपाय इति धातुः अनेकाच वर्तते। धू इति एकः उकारः अच्, पा इति आकारः अच्, यकारोत्तरवर्ती अकारः अच्, त्रयः अचः सन्ति। अनेकाच्त्वात् अस्मात् धातोः लिटि परे आम् प्रत्यये तस्मिन् परे धातोः अकारस्य अतो लोपः इति लोपे वर्ण सम्मेलने धूपायाम् इति रूपं भवति। लिटः लुक् भवति आमः इति सूत्रेण। तदनन्तरं क्रियलिट् भूलिट् अस्लिट् इति त्रयाणाम् अनुप्रयोगो भवति। अतः त्रिविधानि रूपाणि भवन्ति। क्रियलिट् इत्यनुप्रयोगे धूपायाञ्चकार धूपायाञ्चक्रतुः धूपायाञ्चक्रुः धूपायाञ्चकर्थ धूपायाञ्चक्रतुः धूपायाञ्चक्रः धूपायाञ्चकार धूपायाञ्चकर धूपायाञ्चक्रिव धूपायाञ्चक्रिमः। भूलिट् इत्यनुप्रयोगे धूपायां बभूव धूपायां बभूवतु धूपायां बभूवुः धूपायां बभूविथ धूपायां बभूवतु धूपायां बभूव धूपायां बभूव धूपायां बभूविव धूपायां बभूविम। अस्लिट् इत्यनुप्रयोगे धूपायामास धूपायामासतु धूपायामासुः धूपायामासिथ धूपायामासतु धूपायामास धूपायामास धूपायामासिव धूपायामासिम। आय प्रत्ययाभावे धूप धातोः रूपाणि भवन्ति। धूप धातोः लिटि लिटः स्थाने तिवाद्यादेशे तिवादीनां स्थाने नलाद्यादेशे धातोर् द्वित्वे पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे अभ्यास कार्ये हलादिशेषे धकारस्य जस्त्वे दकारे अभ्यासे चर्चा इति सूत्रेण किं रूपं भवति? धू धूप अ सम्मेलने दुधूप दुधूप दुधूपतुः दुधूपुः दुधूपिथ दुधूपतुः दुधूप दुधूप दुधूपिव दुधूपिम। लुटि धूपिता धूपितारौ धूपितारः धूपितासि धूपितास्ता धूपितास्थ धूपितास्मि धूपितास्मः धूपितास्मः इति आय प्रत्ययाभावे रूपाणि। आय प्रत्यय पक्षे तु धूपायिता धूपायितारौ धूपायितारः धूपायितासि धूपायितास्थः धूपायितास्थ धूपायितास्मि धूपायितास्वः धूपायितास्मः। एवं लिटि लकारे आय प्रत्यय पक्षे धूपायिष्यति धूपायिष्यतः धूपायिष्यन्ति धूपायिष्यसि धूपायिष्यथ धूपायिष्यथ धूपायिष्यामि धूपायिष्यावः धूपायिष्यामः। आय प्रत्ययाभावे धूपिष्यति धूपिष्यतः धूपिष्यन्ति धूपिष्यसि धूपिष्यथ धूपिष्यथ धूपिष्यामि धूपिष्यावः धूपिष्यामः। लोट् लकारः सार्वधातुक लकारो वर्तते।
अतः तत्र नित्यं भवति आय प्रत्यय एक विधम एक रूपम भवति। लोटी लकारे रूपाणि भवन्ति धूपायतु धूपायतात् धूपायतां धूपायन्तु धूपाय धूपायतात् धूपायतं धूपायत धूपायानि धूपायाव धूपायाम। एवमेव लङि अधूपायत अधूपायताम अधूपायन अधूपायः अधूपायतम अधूपायत अधूपायम अधूपायाव अधूपायाम। विधिलिंगी धूपायेत धूपायेताम धूपायेयुः धूपायेः धूपायेतम धूपायेत धूपायेयम धूपायेव धूपायेम। आशीर्लिंग आर्धातुक लकारो वर्तते तत्र केन सूत्रेण भवति आर्धातुक संज्ञा। आशिषिलिंगी सूत्रं किमस्ति लिंगाशिषि आशिषि लिंगस्तिं आर्धातुक संज्ञा स्यात्। लिंगाशिषि इत्यनेन आर्धातुक संज्ञा भवति किदाशिषि इत्यनेन कित् संज्ञा भवति। आशीर्लिंगादेशानां तो तत्र आय प्रत्ययो विकल्पेन भवति। आय प्रत्यय पक्षे धूपाय्यात् धूपाय्यास्तां धूपाय्यासुः धूपाय्याः धूपाय्यास्तं धूपाय्यास्त धूपाय्यासं धूपाय्यास्व धूपाय्यास्म। तत्र धूपाय धातोः अकारस्य अतो लोपः इति लोपो भवति। अतो लोपः इति सूत्रार्थः स्मर्यते। अतो लोपः इति सूत्रस्य कः अर्थः। अर्धातुकोपदेशे यद अकारान्तं तस्य अकारस्य लोपो भवति अर्धातुके परे। अर्धातुक प्रत्ययः अस्ति यासु डागम विशिष्टः तिङ् लिङ्गादेशः तस्मिन् परे अकारान्तः वर्तते धूपाय इति धातुः तस्य यः अन्त्यः अकारः तस्य लोपो भवति यतो हि सः आर्धातुकोपदेश काले अकारान्तः अस्ति। आशीर्लिंग विधान काले धातुः धूपाय इति अकारान्तः अस्ति। अतः तस्य अकारस्य तस्मिन् प्रत्यये परे लोपो भवति। लोपे कृते धूपाय्यात् इत्यादीनि रूपाणि भवन्ति। आय प्रत्ययाभावे तु धूप धातुः अस्ति तस्मात् धूप्यात् धूप्यास्तां धूप्यासुः धूप्याः धूप्यास्तं धूप्यास्त धूप्यासं धूप्यास्व धूप्यास्म इति रूपाणि। एवमेव लुङि लकारे लुङ् लकारः अपि अर्धातुक संज्ञकः अस्ति। तत्र चिलिः प्रत्ययः अस्ति चिलेः आदेशः सिच अस्ति सः अर्धातुक संज्ञकः अस्ति। अर्धातुकं शेषः तिंशिद्भ्यः अन्यः धातुरिति विहितः प्रत्ययः अर्धातुक संज्ञो भवति। तिंशिद्भ्यः अन्यः धातुर्विहितः प्रत्ययः अस्ति सिच स अस्ति अर्धातुक संज्ञकः। अतः तस्मिन् परे अपि तद्विवक्षायाम् अपि परे इति न वक्तव्यं विवक्षायाम् इति विषय सप्तमी वर्तते अर्धातुके इत्यत्र। लुङ् प्रत्यय विधानात् प्रागेव भवति आय प्रत्ययः सः अर्धातुक विवक्षायां विकल्पेन भवति। अर्धातुक आय प्रत्यये कृते सति धूपाय इति धातुः जातः तस्मात् धातोः लुङि लकारे रूपाणि भवन्ति अधूपायीत् अधूपायिष्टाम् अधूपायिषुः अधूपायीः अधूपायिष्टम् अधूपायिष्ट अधूपायिषम् अधूपायिष्व अधूपायिष्म। आय प्रत्याभावे धूप धातोः रूपाणि अधूपीत् अधूपिष्टाम् अधूपिषुः अधूपीः अधूपिष्टम् अधूपिष्ट अधूपिषम् अधूपिष्व अधूपिष्म। एवमेव लृङि लकारे अपि लृङः आर्धातुकत्वात् तत्रस्य प्रत्ययः आर्धातुकः वर्तते तस्मिन् तस्तद्विवक्षायाम् अपि आय प्रत्ययो विकल्पेन भवति। आय प्रत्ययान्तस्य रूपाणि सन्ति
अधूपायिष्यत् अधूपायिष्यताम् अधूपायिष्यन् अधूपायिष्यः अधूपायिष्यतम् अधूपायिष्यत अधूपायिष्यम् अधूपायिष्याव अधूपायिष्याम। आय प्रत्ययाभावे धूप धातु रूपाणि अधूपिष्यत् अधूपिष्यताम् अधूपिष्यन् अधूपिष्यः अधूपिष्यतम् अधूपिष्यत अधूपिष्यम् अधूपिष्याव अधूपिष्याम। एवं च धूप धातु रूपाणि सर्वाणि जातानि। अत्र ग्रंथे कानिचित् रूपाणि लिखितानि वर्तन्ते। धूपायति इति लटि धूपायांचकार इति आय प्रत्यय पक्षे लिटि दुधूप इति आय प्रत्ययाभावे लिटि धूपायितासि धूपितासि एते द्वे रूपे लुटि लकारे मध्यम पुरुषैक वचने एकः आय प्रत्यय पक्षे धूपायितासि अन्यः आय प्रत्ययाभावे धूपितासि। अस्माभिस्तु सर्वाणि रूपाणि कंठतः निगदितानि। अग्रे धातुः अस्ति जप जल्प व्यक्तायां वाचि। व्यक्तोच्चारणे व्यक्त शब्द प्रकाशने स्पष्ट शब्द कथने एते धातु स्वरूपे वर्तेते। जप धातुः मानसे अर्थे अपि वर्तते। अग्रे उक्तं जप मानसे च यत्र उच्चारणं न भवति मनसि एव उच्चारणं भवति शब्दानां बहिः प्रकाशनं मुखात् न भवति सः जप भवति। उच्चारणे अर्थे अपि जपः अस्ति मानसोच्चारणे अर्थे अपि जपः अस्ति। जप धातोः रूपाणि लटि जपति जपतः जपन्ति जपसि जपतः जपतः जपामि जपावः जपामः। लिटि जजाप जेपतुः जेपुः जेपिथ जेपतुः जेप जजाप जजप जेपिव जेपिम। लुटि जपिता जपितारौ जपितारः जपितासि जपितास्तः जपितास्तः जपितास्मि जपितास्वः जपितास्मः। लिटि जपिष्यति जपिष्यतः जपिष्यन्ति जपिष्यसि जपिष्यथः जपिष्यतः जपिष्यामि जपिष्यावः जपिष्यामः। लोटि जपतु जपतात् जपतां जपन्तु जप जपतात् जपतं जपत जपानि जपाव जपाम। लङि अजपत अजपताम् अजपन् अजपः अजपतम् अजपत अजपम् अजपाव अजपाम। विधिलिंगी जपेत जपेताम जपेयुः जपेह जपेतम जपेत जपेयम जपेव जपेम। आशीर्लिंगी जप्यात् जप्यास्ताम जप्यासु जप्याः जप्यास्तम जप्यास्त जप्यासम जप्यास्व जप्यास्म। लुङि रूपद्वयं भविष्यति। केन कारणेन रूपद्वयं कथं भविष्यति? वृद्धि विकल्पो भवति। केन सूत्रेण वृद्धि विकल्पो भवति? अतो हलादेर लघोः। हलादिः धातुः अस्ति जप धातुः तस्य लघुः अकारः वर्तते। तस्य अकारस्य लुङि लकारे सिचि परे इडादौ सिचि परे वृद्धिर्विकल्पेन भवति। बदव्रज हलन्तस्याच इति सूत्रेण प्राप्तायाः वृद्धेः नेति इति निषेधो भवति। पुनः अनेन सूत्रेण वृद्धिः विकल्पेन विधीयते। जप धातुः हलादिः अस्ति हलन्तः अस्ति तस्य उपधायाम् अकारः अस्ति तस्य अकारस्य विकल्पेन वृद्धिर्भवति। वृद्धि पक्षे रूपाणि भवन्ति अजापीत अजापिष्टाम अजापिषुः अजापीः अजापिष्टम अजापिष्ट अजापिषम अजापिष्व अजापिष्म। वृद्ध्यभावे अजपीत अजपिष्टाम अजपिषुः अजपीः अजपिष्टम अजपिष्ट अजपिषम अजपिष्व अजपिष्म। दृङि अजपिष्यत् अजपिष्यताम् अजपिष्यन् अजपिष्यः अजपिष्यतम् अजपिष्यत अजपिष्यम् अजपिष्याव अजपिष्याम। एवमेव जल्प धातोः अपि
लटि जल्पति इत्यादि निरूपाणि भवन्ति। लिटि जजल्प जजल्पतुः जजल्पुः। अत्र हेत्वाभ्यास लोपो भवितुं नार्हति। कुतो नार्हति? यतोहि असंयुक्त हल मध्यस्थः न वर्तते। अकारः लकार पकारयोः संयोगः अस्ति। परः संयोगः अस्ति, अतः संयोगात् पूर्वस्य अकारस्य एत्वं न भवति। लुटि जल्पिता लिटि जल्पिष्यति लोटि जल्पतु लङि अजल्पत विधिलिंगी जल्पेत आशीर्लिंगी जल्प्यात लुङि अजल्पित लिंगी अजल्पिष्यात्। जप मानसे च इति उक्तमेव। अग्रे वर्तते चप सांत्वने। सांत्वना प्रदाने चप धातु वर्तते। यह सांत्वयति सः चपति। जप धातु रूपाणि जप धातुवत्। लटि चपति लिटि चचाप चेपतु चेपुः लुटि चपिता लिटि चपिष्यति लोटि चपतु लङि अचपत विधिलिंगी चपेत आशीर्लिंगी चप्यात लुङि अचापित अचपित लिंगी अचपिष्यात्। शप समवाये अयं धातुः श्रोपदेशः वर्तते। आदिः उपदेशे मूर्धन्य षकारः वर्तते। तस्य धात्वादेः शः सः इति दन्त्यादेशो भवति। आदेशानन्तरं सप धातुः भवति। सप एकः तालव्यादिः शप वर्तते। शप आक्रोशे शः अन्यः। अयं सप अस्ति दन्त्यादिः। अस्य अर्थः कः? समवायः। अत्र समवाय शब्दस्य कः अर्थः? प्रायः समवाय शब्दः समूह भवने अर्थे प्रयुज्यते। यत्र समूहिताः भवन्ति जनाः समवेताः भवन्ति तत्र अर्थे उच्यते अयं विदुषां समवायः। त्वामस्मि वच्मि विदुषां समवायोऽत्र तिष्ठति। कश्चन कञ्चित् संबोधयति त्वामस्मि वच्मि अहम् अत्र अस्मि अहं त्वां वच्मि प्रबोधयामि। किम्? अत्र यत्र वयं स्थिताः तत्र सामान्यजनाः न सन्ति उपविष्टाः। तर्हि के सन्ति? विदुषां समवायः अत्र वर्तते। समवाय समूह समाज सभा। किन्तु अत्र तस्मिन् अर्थे समवाय शब्दो नास्ति। तर्हि कः अर्थः अस्ति? उच्यते ग्रन्थकारेण समवायः सम्बन्धः। सम्बन्ध सामान्यतया संबंध मात्रं समवाय शब्देन गृह्यते, न तु संबंध विशेषः। यः न्यायादिषु शास्त्रेषु प्रसिद्धः नित्य संबंध समवायः स न संबंध सामान्यतया संबंध मात्रे अर्थे अस्य प्रयोगः। सम्यक् अवबोधो वा अवबोधः ज्ञानं सम्यक् ज्ञानं सम्यक् बोधः तस्मिन् अर्थे अपि अयं धातुः वर्तते। कः धातुः? सप धातुः। सप धातोः रूपाणि अपि तथैव भवन्ति यथा जप धातोः चप धातोः। लटि ससप सप लटि सपति सपति सपतः सपन्ति। लिटि ससाप सेपतुः सेपुः लुटि सपिता लिटि सपिष्यति लोटि सपतु सपतात् लङि असपत विधिलिंगी सपेत आशीर्लिंगी सप्यात लुङि असापीत असपीत लिंगी असपिष्यात्। अग्रे अस्ति रप लप व्यक्तायां वाची। व्यक्त शब्दोच्चारणे व्यक्त वचन प्रकाशने यथा उपरि द्वौ धातु उक्तौ जप जल्प व्यक्तायां वाची तथैव
एतौ धातु अपि व्यक्तायां वाचि अर्थे वर्तेते। एकः रप धातुः अन्यः लप धातुः। लोके लप धातोः प्रयोगस्तु बाहुल्येन भवति। रप धातोः प्रयोगः यत्र कुत्रैव लभ्येत, बाहुल्येन प्रयोगो नास्ति रप धातोः। जप धातोस्तु नितराम् अतिशयेन प्रयोगः अस्ति। तथैव जल्प धातोः अपि केचित् धातवः बाहुल्येन प्रयुक्ताः सन्ति, अन्ये केचन यत्र कुत्रैव प्रयुक्ताः लभ्यन्ते। अस्माभिः रूपाणि तु सर्वेषां धातूनां वक्तव्यानि। रप धातोः रूपाणि लटि रपति, लिटि रराप रेपतुः रेपुः, लुटि रपिता, लृटि रपिष्यति, लोटि रपतु, लङि अरपत्, विधिलिङि रपेत, आशीर्लिङि रप्यात्, लुङि अरापीत अरपीत, दृङि अरपिष्यत्। एवमेव द्वितीयस्य लप धातोः लटि लपति, प्र इत्युपसर्गयोगे प्रलपति, प्रलपनं प्रलापः, संग इति उपसर्गयोगे संलपति संलापः, वि इत्युपसर्गयोगे विलपति विलापः। उपसर्गयोगेन धातोः अर्थाः विपरिवर्तिताः भवन्ति। उपसर्गवशात् धात्वर्थो अन्यत्र अन्यत्र नीयते। उपसर्गेण धात्यर्थो बलादन्यत्र नीयते। प्रहाराहार संहार विहार परिहारवत्। तथैव लप धातुः प्राक् प्रादीनाम् उपसर्गाणां प्रयोगे ते भिन्नः भिन्नः अर्थाः भवन्ति। विलापः अर्थः भिन्नः, संलापः अर्थः भिन्नः, प्रलापः अर्थः भिन्नः। यः अयुक्तं बहु वदति तस्य कृते उच्यते अयं प्रलपति, अयं प्रलापं करोति। तस्य वचनस्य महत्त्वं न केनापि स्वीक्रियते। यः अयुक्तं बहु भाषते सः कः भवति? वाचालः। यः युक्तं बहु भाषते सः भवति वाग्मी। आलजाटचौ बहुभाषिणी। लप धातोः रूपाणि लटि लपति, लिटि ललाप लेपतुः लेपुः, लुटि लपिता लृटि लपिष्यति, लोटि लपतु लङि अलपत्, विधिलिङि लपेत, आशीर्लिङि लप्यात्, लुङि अलापीत अलपीत, लृङि अलपिष्यत्। चुप मंदायां गतौ, मंद गति अर्थे अयं धातुः वर्तते। हिंदी भाषायां तो चुप शब्दस्य प्रयोगः भवति मौनाकलन कलने, चुप रह अर्थात मौनम आकलय। अत्र धातुः अस्ति मंदगमने अर्थे। चुप धातोः प्रयोगः लटि चोपति उपधागुणो भवति, लिटि चुचोप चुचुपतुः चुचुपुः अतुषादीनां कित्वात् तेषु गुणो न भवति। लुटि चोपिता लृटि चोपिष्यति, लोटि चोपतु लङि अचोपत्, विधिलिङि चोपेत, आशीर्लिङि चुप्यात्। तत्र गुणो न भवति। कस्मात् कारणात् न भवति? सूत्रं पूर्वमेव उक्तं किदाशिषि, आशिषि लिंगो यासुट् कित् भवति, कित्वात् तस्मिन् परे गुणस्य किंपि च इति निषेधो भवति। अतः गुणाभावे रूपं भवति चुप्यात्। लुङि अचोपीत लृङि अचोपिष्यत्। चुप धातु अत्र के कानिचित् रूपाणि उक्तानि चोपति लटि चुचोप लिटि चोपिता लुटि।
तुप तुम्प त्रुप त्रुम्प तुफ तुम्फ त्रुफ त्रुम्फ एते सर्वे हिंसार्थाः वर्तन्ते। हाँ? तुप धातोः रूपाणि लटि तोपति लिटि तुतोप तुतुपतुः तुतुपुः लुटि तोपिता लृटि तोपिष्यति लोटि तोपतु लङि अतोपत विधिलिङि तोपेत आशीर्लिङि तुप्यात् लुङि अतोपीत लृङि अतोपिष्यत्। निर्दिष्टोऽस्मि अत्रैव पाठविरामं विधातुम् अतः भवतु। अवशिष्टानां धातूनां रूपाणि अग्रिमे पाठे वक्ष्यन्ते। अत्रैव भवतु विरामः। ओम शांति शांति शांति।